श्री सौंदर्यलहरी स्तोत्रम्। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयां सम्पांसुं तव चरणपङ्गेरुहभवम् विरिञ्चिः सञ्चिन्विरचयति लोकानविकलं। वहत्येनं शौरिः कथमपि सहस्रेण शिरसा हरः संक्षुब्धैनं भजति वसितोद्धूलनविधिम्। अविद्यानाम् अन्तस्तिमिरमिहिरदीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी। दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रामुररिपुवराहस्य भवति। त्वधन्यः पाणिभ्यामभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभीत्यभिनया। भयात्रातुं धातुं बलमपि च वाञ्छा समधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्यः प्रणतजनसौभाग्यजननीं पुराणारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनाम् अप्यन्तः प्रभवति हि मोहाय महताम्। धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिका वसन्तः सामन्तो मलयमरुदायो धनरतः। तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्घात्वे लब्ध्वा गतिदमनङ्गो विजयते। क्वणत्काञ्चीधामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरच्चन्द्रवदना। धनुर्बाणान् पाशं सृणिमपि ददातलै पुरस्तादास्तां नः पुरमतितुरागो पुरुषिका। सुधा सिन्धोर्मध्ये सुविटपि वाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे। शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्या कतिचन चिदानन्दलहरीं। महीं मूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मलितमाकाशमुपरि। मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सह रगसि पत्या विहरसे। सुधाधारासारैश्चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसामां नायमगसः। अवाप्य स्वां भूमिं भुजगणिभमद्युष्टवलयं स्वमात्मानं कृत्वा स्वपि शुककुण्ठे कुहरिणी। चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः। चतुश्चत्वारिंशत् वसुदलकलास्रतृवलय त्रिरेखाभिः सार्धं तव शरणकोणाः परिणताः। त्वदीयं सौन्दर्यं तु हिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः। यदा लोकौत्सुक्यादमरललना यान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिश आयुज्य पदवीं। नरं वर्षीयां संनयन विरसं नर्मसु झटं तवापाङ्गालोके पतितुमनुधावन्ति शतशः। गलद्वेणीबन्धा कुच्चकलशविस्रस्तविचया हठात् त्रुट्याकाञ्च्यो विगलितधूकूला युवतयः। क्षितौ 55 विषमधिकपञ्चाशदुदके हुताशे 62 द्विविस्तिष्ठत्रिंशन्मनसि च 64 ये मयूकास्तेषामप्युपरि तव पादाब्बुजयुगम्। शरज्योत्स्नात् शुद्धां शशियुत जटाजूटमकुटां वरस्त्रासत्राणस्फटिकघटिका पुस्तककरां सकृण्णत्वां नत्वा कथमिव सतां सन्निदधते
मधुक्षीरद्राक्षात् मधुरीनाः पणितयः कवीन्द्राणां चेतः कमलवनभालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्तास्तरुणतरशृङ्गालरगरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्करुचिभिः वशिन्याद्याभिस्त्वां सकजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति मगतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वाम् उर्वी तरुणिमणिमग्नां स्मरसि यः भवन्त्यस्यत्र स्वत्वनहरिणशालीननयनाः सगोर्वश्या कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य दददो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलां ससद्यः संक्षोभं नयति वनिता इत्यधिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगां किरन्तीमङ्गेभ्यः किरणनिकुरुम्भामृतरसं हृदि स्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्तादिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेका तन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां मगापद्माठव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो ददति परमाह्लादलगरीं भवानि त्वं दासे मयि वितरदृढकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्रस्फुरमकुटनीराजितपदां त्वया कृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्थं शम्भोरपरमपि शङ्के कृतमभूत् यदेतद्रूपं सकलमरुणाभं तृणयनं कुचाभ्यामानम्रं कुटिलशशिशूडालमकुटम् जगत्सूते धाता अरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेतस्त्वमपि पुरीशस्तिरयति सदा पूर्वः सर्वं तदितमनुगृह्णाति च शिव तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयाः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा तव चरणयोर्या विरचिता तथा यत्तत्पादोद्वगणमणिपीठस्य निकटे स्थिता ह्येते शश्वन्मुकुलितकरोत्तं समकुटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति दणदो याति निधनम् वितन्द्रीमागेन्द्री विततिरपि सम्मीलितदृशा महासंसारेऽस्मिन् विगरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणमर्कणाद्यागुतिविधिः प्रणामः संवेशः सुखमखिलमात्पार्पणदृशा सपर्यापर्यायस्तव भवतु यन्मे विलसितो सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे विदिशतमकाद्यादिविशदः करालं यक्ष्वेलं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननिताटङ्कमहिमा किरीटं वैरिञ्चं वरिकरपुरः कैटबबिद कटोरे कोटीरे खलसि जगिजम्बारिमकुटो प्रणम्रे श्वेतेषु प्रसभमुपयास्तस्य भवनो भवस्यामुत्साने तवि परिजनोक्तिर्विजयते स्वदेगोद्भूतोभिः गृणिभिरणिमाध्याभिरयितो निषेव्ये नित्ये त्वाम् अगमिति सदा भावयति यः किमाश्चर्यं तस्य तृणयन समृद्धिं तृणयतो महासंवर्ताग्निर्विरचयति नीराजनविधिं चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं
सितस्तत्तत्सिद्धिर्प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धान्ध किल पुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतदलितम् शिवः शक्तिः कामक्षितिरतरविः शीतकिरणः स्मरो हंसः शक्रस्तनु च परामारहरयः अमीगृण्लेकाभिः त्रिशिभिरविनसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं धृतयमिदमादौ तव मनोः निदायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशदैः शरीरं त्वं शम्भो शशिमिगिरवक्षोरुहुयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषीत्ययमुभयसाधारणतया सितः सम्बन्धो वां सरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमामस्त्वं भूमिस्त्वयि परिणतायां न हि परो त्वमेव स्वात्मानं परिणमयुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्त्वं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवसमानव्यवसितां ययोकान्त्या यान्त्या शशिकिरणसारूप्य सरणेः विदूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलः संवित् कमलमकरन्दैकरसिकं भजेऽहं सध्वन्तं किमपि मगतां मानसचरा यदा लापादट्टादशगुणितविद्या परिणतिः यदा धत्ते दोषाङ्गुणमखिलमद्भ्यः पयगिव तव स्वादिष्टानि उतवगमधिष्ठाय निरतं तमीडे संवर्तं जननि मगतीं तां च समयां यदा लोके लोकान् दगति मगती क्रोधकलिते दयार्द्या या दृष्टिः शिशिरमुपचारं रचयति तडित्वन्तं शक्त्या तिमिरपरिपन्तिस्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषा तव श्यामं मेघं कमपि मणिपूरैकशरणो निषेवे वर्षन्तम् अरमिहिरतप्तं त्रिभुवनो तवाधारे मूले सकसमयया लास्यपरया नवात्मानं मन्ये नवरसमहा अण्डवर्णतो उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनन जनकीमज्जनगद्यो गतैर्माणिक्यस्त्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्चायाच्चुरणशबलं चन्द्रशकलो धनुःशौरासीरं किमिति न निबध्नाति दिशणां तुणोतु ध्वान्तं न स्तुलितदलितेन्धीवरवणो गणस्निग्धक्षण्णं चुकरनिकुरुम्भं तव शिवे यदीयं सौरभ्यं सगजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमतनवाटी विटपिना तणोतु क्षेमं नस्तव वदनसौन्दर्यलहरी परिवागस्रोतः सरणिरिव सीमन्तसरणिः वगन्ती सिन्धूरं प्रबलकभरी भारतिमिरः द्विषां वृन्दै बन्धीकृतमिव नवीनार्कनिकिरणो अराळै स्वाभाव्यादलिकलभसश्रीभिरलिकै परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचिकरुचिरे सुगन्धौ माध्यन्ति स्मरदगणचक्षुर्मधुलिकः लाटं लावण्यद्युतिविमलभाभाति तव द्वितीयं तन्मध्ये मकुटघटितं चन्द्रशकलो विपर्यासन्यासात् उभयमपि सम्भूय च मितः सुदालेपस्यूतिः परिणमतिराकाशिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयङ्गव्यसनिनी
त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणो धनुर्मध्ये सव्ये तरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूण्टान्तरमुमे अगस्सूते सव्यं तव नयनमर्कात्मतनया त्रियामां वामं ते सजति रजनीनायकतया तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचिरम् विशाला कल्याणी स्फुटरुचिरराध्या कुवलयै कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया त्वं तत्तन्नाम व्यवहरण योग्या विजयते कवीनां सन्दर्भस्तबकमकरन्दैकरसिको कटाक्षौ व्याक्षेप भ्रमरकलभौ कर्णयुगलो अमुञ्चन्तौ दृष्ट्वा तव नरसास्वादतरला सूया संसर्गादलिकनयनं किञ्चिदरुणम् शिवे शृङ्गारार्धाददिरजने कुत्सणपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुघसौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि ददति पुरां भेत्तुश्चित्तप्रशमरस विद्रावणबले इमे नेत्रे गोत्रादरपतिकुलोत्तं सकलिके तवा कर्णाकृष्टस्मरशरविलासं कलयतः विभक्तस्त्रैवन्यं व्यतिकरितलीलाञ्चनतया विभाति त्वन्नेत्रत्रितयमिदमीशानदयिते पुनः स्रष्टुं देवान् दृहिणः हरिरुद्रानुपरतान् अजः सत्वं बिभ्रत्तमयिति गुणानां त्रयमिव पवित्रीकर्तुं न पशुपतिपराधीनहृतये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गातपणतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनगो निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्यागुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयनपैशून्यचकिता निलीयन्ते तो ये नियतमणिमेषाः सफरिकाः इयं च श्रीभत्तच्छदपुटकपाटं कुवलयो जगाति प्रत्यूषे निशितविटवय्य प्रसवि विघटय्य प्रविशति दृशाध्रादीयस्याधरदलितनीलोत्पलरुचा दवीयां संधीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिनियता वने वाहम्येव समकरनिपातो हिमकरः अरालं ते पाळीयुगलमगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुको तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् न पाङ्गव्यासङ्गो दिशति सरसन्धानदिशना स्फुरद्गण्डा भोगप्रतिफलितताटङ्गयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्यद्रुह्यत्यवनिरथममर्केन्दुचरणं मगावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सूक्ति अमृतलगरी कौशलगरीः पिबन्त्याः शर्वाणि श्रवणचुळुकाभ्यामविरला चमत्कारश्लाघा चलितशिरसः कुण्डलगणो जनत्कौरैर्धारै प्रतिवचनमाचष्ट इव ते असौ नासावंशस्तु गिरिवंशध्वजपटी त्वदीयो निधीयः पळतु फलमस्माकमुचिता वगन्त्यर्कर्मुत्वा शिशिकरनिश्वासगलितं समृद्ध्या यत्तासां बहिरपि च मुक्ता मणिधरः प्रकृत्या रक्तायास्तव सुदधिजन्तच्छदरुचे प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रमुलता
न बिम्बं व्यबिम्ब प्रतिफलन नराघादनुनितं तुलामध्यारोढुं कथमिव विलञ्चेत कलया स्मिरज्योत्स्नाज्जालं तव वदनचन्द्रस्य पिबदां चकोराणामासीत् ततिरसदया चज्जुडडिमा अतस्ते शीतांशोरमृतलगरीमम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्चिकधिया अविश्रान्तं पत्युर्गुणगणकथां म्लेडनजपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनाया स्फटिकदृशदच्छन्दविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यानपहृतशिरस्रैकवचिभिः निवृत्यै चण्डां शत्रुपुरहरनिर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविदकदर्पूरसबला विलीयन्ते मातस्तव वदनताम्बूलकबलाः विपच्या गायन्ति विविधमपवादं पशुपतेः त्वया रब्धे वक्तुं चलितशिरसा साधुवचने तदीयै माधुर्यैरपलनिपतन्त्रीलरवां निजाम्बीनां वाणी निचुलयति चोलेन निभृता कराग्रेण स्फट्टं तु गिरिना वत्सलतया गिरीशेणोदस्तं मुकुरधरपाणाकुलतया करग्राह्यं शम्भोर्मुखमुकरवृन्दं गिरिसुते कथङ्कारं भ्रूमस्तव चिबुकमौपण्यरगिता भुजाक्लेशान्नित्यं पुरदमयितुः कण्टकवती तव ग्रीवा दत्ते मुखकमलनालश्रियमिया स्वतश्वेताकाला गुरुबहुलजम्भालमलिमा मृणालीलालित्यं वगति यददो हारलतिका गले रेखास्तिस्रो गतिगमकतीतैकनिपुणे विवागव्यानद्ध प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरबुभां त्रयाणां ग्रामाणां स्थितिनियमसीमा न युवते मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिर्सौन्दर्यं सरसिजभवस्तौति वदनैः न केभ्यस्तन्त्रस्तप्रथममतमानन्दकरिपो चतुर्णां शीर्षाणां सममभयास्तार्पणधिया नकाणामुद्योतैनवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मीचरणतललाक्षारसचनं समं देवी स्कन्द विपवदनपीतं स्तनयुगं तवेदं न खेदम् अरतु सततं प्रश्नुतमुखा यदा लोक्याशङ्का कुलितहृदयो आसजनकः स्वकुम्भौ ह्येरम्बः परिमृशति हस्तेन झटिति अमूते वक्षोजा अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मादविदितवधू सङ्गरसिकौ कुमारावध्यापि द्विरदवदनक्रौञ्चदलनौ वगत्यम्बस्तम्बेरदनुजकुम्भप्रकृतिभिः समारब्धां मुक्तामणिभिरळमलां हारलतिकां कुचा भोगो बिम्बादररुचिभिरन्तक्षबलितां प्रतापव्यामिश्रां पुरदमयितुः कीर्तिमव्यते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पाराभारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्यतवय कवीनां प्रौढानामजनिकमनीयः कवयिता हरक्रोधज्वालावलिभिरवलीढेन वपुषा गभीरे तेनाभि सरसि कृतसङ्गो मनसि च समुत्तस्थौ तस्मादचलतनये धूमलतिका चणस्तां जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चित् जननि तव यद्भाति सुधियां विमर्दादन्योन्यां कुचकलशयो अन्तर्गतं तनुभूतं व्योम प्रविशदिवनाभिं कुहरिणी
स्थिरो गंगावर्तः स्तनमुकुलरोमावलतिका कलावालं कुंडं कुसुमशरतेजो हुतभुजः रतेर्लीलागारं किमपि तवनाभिर्गिरिसुते बिलद्वारं सिद्धे गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण कमलुजो नमन्मूर्ते नारीतिलकशनकैस्तुष्टद इव चिरं ते मध्यस्य कुटिततटिनीतीरकरुणा समावस्थास्तेम्नो भवतु कुशलं शैलतनये कुचौ सद्यस्विध्यत्तटघटितकूर्पासभिदुरौ कशन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भृङ्गादलमिति वलग्नं तनुभुवा त्रिदानद्धं देवी त्रिवलिलवली वल्लिभिरिव गुरुत्वं विस्तारं क्षितिधरवति पार्वती निजान् नितम्बादाच्छिद्य त्वयि हरणरूपेण दिदते अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतिं नितम्ब प्राग्भारः स्थगयति लघुत्वं नयति च खरीन्द्राणां शुण्डान् कनककदली काण्डपटली उभाभ्याम् ऊरुभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युगो प्रणति कठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भस्द्वयमपि पराजेतुं रुद्रं द्विगुणसरगर्भौ गिरिसुते निसङ्गौ जङ्गेते विषमविशिको पाडमकृत यदग्रे दृश्यन्ते दशशरपला पादयुगलीन् नकाग्रच्छत्मानः सुरमुकुटशानैकनिशिताः श्रुतीनां मूर्धानो ददति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ ययोः पाद्यं पातः पशुपतिजटा जूटतटिनी ययोर्लाक्षा लक्ष्मी अरुणहरिचूडामणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसात्वक्तकवले असूयस्त्यत्यन्तं गभिहननाय स्पृहयते पशूनामीशानप्रमदवनकङ्गेलितरवे मृषा कृत्वा गोत्रस्खलनमतवैलक्षणमितं ललारे भर्तारं चरणकमले ताडयति ते चिरादन्तः शल्यं दगणकृतमुन्मीलितरता तुलाकोटिभानिः किलिकिलितमीशानरिपुना हिमानी गन्धव्यं इमगिरिनिवासैकचतुरौ निशायां निद्राणं निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किं पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमटी कर्पूरतुलां कथं वा बागुभ्यामुपयमनकाले पुरभिता यदा दायन्यस्तं दृशति दयमानेन मनसा न कैर्नाकश्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानाम् असत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण दददां दरिद्रेभ्यो भद्रां श्रियमणिशमग्नाय दददौ दाने दीनेभ्यः श्रियमणिशमाशानुसदृशी अममन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मञ्जीनः करणचरणः षट्चरणतां पदन्यासक्रीडा परिचयमिवारब्धु मनसः स्खलन्ते केलं भवनकलहंसा न जगति अतस्तेषां शिक्षां शुभगमणिमञ्चीररणितः चलादाक्षक्षाणं चरणकमलं चारुचरिते गदास्ते मञ्चत्वं दृगिनः हरिरुद्रेश्वरभृतः शिवस्वच्छच्छाया घटितकपटप्रच्छदपटः त्वदीयानां भासां प्रतिफलनगाघारुणतया शरीरी शृङ्गारो रस इव दृशां दोग्धिकुतुको अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीशाभा चित्ते दृशदुपलशोभा कुचतटे वृषं तन्वी मध्ये ऋतुरुरसिजा रोषविषये
जगत्रातुं शम्भोर्जयति करुणा काचिदरुणा कलङ्गः कस्तूरी नजनिकरबिम्बं जलमयं कलाभिः कर्पूरैः मरकतकरण्डं निबिडितं अतस्त्वद्भोगेन प्रतिदिनमिदं नित्यकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरा रातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणा नाम सुलभा तथा ह्येते नीता शतमकमुखा सिद्धिमतुला तव द्वारोपान्तस्थितिभिरणिमाद्याभिरमराग कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्या को वा न भवति पतिः दणैः मगादेवं जित्वा तव सति सतीनामचरमे कुजाभ्यामासङ्गः कुरवकरतरोऽप्यप्यसुलभः निरामा गुरुदेवीं दृगिणगृगिणीमागम विभो हरे पत्नीं पद्माम् अरसकचरीं मद्रियतनयां तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा मगामाया विश्वं भ्रमयसि परब्रह्ममगिषी कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव निर्धेन जनलो प्रकृत्या मूकाणामपि च कविताकारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसता सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विकरते रते पातिव्रत्यं शिथिलयति रम्येन वपुषा चिरं जीवन्नेव क्षपितपशुपाशौ व्यतिकरः परानन्दाभिक्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकरणीराजविधिः सुधासूतेश्चन्द्रोपलजललवैर्घ्यरचना स्वकीयैरम्बोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिर्यो इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पाद्यपूज्यशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ सौन्दर्यलहरी नाम स्तोत्रं सम्पूर्णम्।